मो विश्वं विष्णुवशत्कारो भूतभाव्या भवत्प्रभो भूतकृत भूतभृत भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषसाक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदाननेता प्रधान पुरुषेश्वरः नारसिंहवापु श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थानुभूतादिनिधि अव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भो आदित्यः पुष्कराक्षो महास्वनः अनादिनिधानो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठा स्थविरोधोऽहम् अग्राहे शाश्वतः कृष्णो लोहिताक्षः पतर्दनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः कमः अनुत्तमो दुराधर्षः कृतज्ञः कृत्यात्मवान् सुरेश शरणं शर्म विश्वरीता प्रजा भवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः विशाखपि अमी आत्मा सर्वयोगविनिश्रितः वसु वसुमना सत्यः समात्मा संमितः समः अमोघ पुंडरीकाक्षो विश्वकर्मा वृषाकतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिश्चचिश्रवाः अमृकः शाश्वतस्थानो वरारोहो महादपाः सर्वगः सर्वविद्भानु विश्वकसेनो जनार्दनः वेदो वेदविताह्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष क्रीता क्रीतः चतुरात्मा चतुर्व्यूह चतुर्तंष्ट्र चतुर्भुजः भाजिष्णु भोजनं भोक्ता सहिष्णु जगदादेजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघ शुचि ऊर्जितः तीन्द्रः समुद्रः सर्गुधतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महुत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश्य वपुषीमान् अमेयात्मा महाद्रिविग महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनुहंस सुपर्णो भुजकोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धता सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुतमो धाम सत्यः सत्यपरक्रमः निमिषोऽवनिमिष सिद्धिवाचस्पति उदारथिः अग्रणीं ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवद्तनो निवृत्तात्मा संवृत संप्रमर्दनः अह संवद्को वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधित विश्वभुक्विघ्नुः सत्कर्ता सकृतः साधु जह्नु नारायणो नरः असंख्येयो अप्रमेयात्मा
विशिष्टशुष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु विषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्पः प्रकाशनः ओजतेजोद्युतिधरः प्रकाश आत्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः ओषधं जगत्सेतुः सत्यधर्मा पराक्रमः भूतभव्यभवत्नाथ पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेष्टशिखण्डी नहुषो वृष क्रोधः क्रोधकृतकर्ता विश्वबाहुमहीधरः अच्युकः प्रथृतप्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्पः प्रतिष्कृता स्कन्दः स्कन्दधरो धर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकतारणतारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविररि सर्वलक्षणलक्षण्यो लक्ष्मीवानसमितिञ्जयः विक्षरो रोहितो मार्गो हेतु दामोदरः सः महीधरो महाभागो वेगवान अमिताशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्लद्वि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नयो नयो अनयः वीरः शक्तिमतां श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः तुथु हिरण्यगर्भः शत्रुघ्नो व्यात्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ट्रीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्कविष्ठो अभूधर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामसमीहनः यज्ञ इज्जो महेजश्च कतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृदः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरतः मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वौषो व्यापी नैकात्मा नैककर्मखतः वत्सरो वत्सलो वत्सि रत्नदर्भूधनेश्वरः धर्मगुबधर्मखद्धर्मी सदसक्षरम् अक्षरम् अविज्ञाता सहस्रांशु विधाता खदलक्षणः
गभस्तिनेमि सत्त्वस्थः सन्हो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो भूपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्गुप्ता कबीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनयोजयः सत्यसन्धो दाशार्ह सात्वतान्पतेः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिर्नन्तात्मा महोदधिजयो अन्तकः अजो महोर्ह स्वाभाव्योजितामिक्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधिर्मातृविक्रमः महर्षि कपिलाचार्यः तज्ञो मेदिनीपतेः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकेतः महावराहो गोविन्दसुषेणः कनकाङ्गदेः गुह्यो गम्भीरो गहनो भुक्तश्चक्रगदाधरः वेधास्वाङ्गोजिततृष्णो त्रिभासङ्काशनो अच्युकः वरुणो वारुणो वीक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यो सहिष्णुगतिसत्तमः सुधन्वा खण्डपरशरदारुणो द्रविणप्रदः दिविस्प्लुक् सर्वदृक्व्यासो वाचस्पतियो निजः त्रिसामा सामगः सामनिर्वाणं भेषजं भिषक संन्यासतृच्छमः शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः बोहितो गोपतिर्गोप्ता वर्षभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमक्लिच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतान्वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रियः श्रीमान् लोकत्रयाश्चर्यः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वत चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितुविक्रमः कालनेमिनिहा वीरः शोरिष्युराजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरि कामदेवः कामपालः कामीकान्त कृतागमः अनिर्देशवपुर्विष्णुवीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मत्र ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मलो ब्रह्मी ब्रह्मज्ञो ब्राह्मलपयः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि स्तव्यास्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः ओर्नः ओरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवि सद्गति सकति सत्ता सद्घोति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वसुनिलयो अनलः दर्पः दर्पदोदितो दुर्धरो अथापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकोनैकः सवः कः किन्यत तत पद्मनुत्तमम् लोकबन्धो लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हीमाङ्गो वराङ्ग चन्दनाङ्गदीवीरः विषमः शून्यो घृताशीरच्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधिक सुमेधा मेधजो धन्य सत्यमेधाधराधरः
तेजो वृषोऽथतिधर सर्वशस्त्रभीतान्वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गदिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगर सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजसन श्रृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ सर्ववागीश्वरेश्वर महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो अनिलः अमृतांशो अमृतवपु सर्वज्ञः सर्वतोमुखः सुलभ सुव्रताः सिद्धशत्रुजिष्ठत्रुतापनः न्यग्रोधूदुम्बारो अश्वत्थचानुरान्द्रनिषूदनः सहस्रार्चिः सप्तजिह्व सप्तैध सप्तवाहनः अमूर्तिरनघो अजिम्प्लो भयखुद्भयनाशनः अरोवैहातकशस्तूलो गुणाभिर्निर्गुणो महान् अधृतस्वधृतस्वस्य प्रभंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः अश्रामश्रमनक्षाम सुपर्लो वायुवाहनः धानोर्धरो धानोर्वेदो दन्दो दमयितागमः अपराजित सर्वसहो नियङ्कानियमूयमः सत्त्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्रायः प्रियर्हो अर्ह प्रियकृतर्प्रीतिवर्धनः विहाय सगतिर्ज्योतिषुरुचिहुत भुगविभू रविर्विलोचन सूर्यसवितारविलोचनः अनन्तो भूत भुक्भुक्त सुखदो नैकजोऽग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमाद्भुतः सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्ति दस्वस्ति केतः स्वस्ति स्वस्ति भुक् स्वस्ति दाक्षिणः अरोद्रः कुण्डली चक्री विक्रम्योजितशासनः शब्दातिगः शब्दसः शिशिरशर्वरीकरः अक्रूरः कृशनो दक्षो दक्षिरक्षमेनाम्बरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीराः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युभयापः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिरभूर्भो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजादरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पनः प्रमाणं प्राणनिलयः प्राणभत प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्मं मृत्युजरातिकः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञाङ्कक्रकयज्ञबुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिश पापनाशनः शङ्खभिर्नन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षो
शोभ्य सर्वप्रहरणायुध ॐ नमः इति। वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु। वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवोऽभिरक्षतु।